अन्वयः अन्वयार्थः। एकम् एकम् इति संख्या। दश दश इति संख्या। शतं शतम् इति संख्या। च अपि। सहस्रं सहस्रम् इति संख्या। तु अपि। अयुतनियुते अयुतं नियुतं च। तथा एवं प्रकारेण। प्रयुतं प्रयुतम् इति संख्या। कोट्यर्बुदं कोटिः अर्बुदं च। वृन्दं वृन्दम् इति संख्या। स्थानात् स्थानम् एकस्मात् स्थानात् अग्रस्थानं यावत्। दशगुणं दश इति संख्यया गुणितं स्यात् भवेत्। आशयः एकं दश शतं सहस्रम् अयुतं नियुतं प्रयुतं कोटिः अर्बुदं वृन्दं च क्रमेण दशगुणिताः संख्याः भवेयुः।